ఏడవది దశకం హిరణ్యగర్భ ఉత్పత్తి సాంత్రానందారాహం ఏవం దేవచతుర్దశాత్మక జగద్రూపేణ జాతా పునః తస్యోర్త్వం ఖలు సత్యలోకనిలయే జాతోసి తాత స్వయం యం సంసంధి హిరణ్యగర్భమఖిల త్రైలోక్యజీవాత్మకం యో భూత్ స్ఫీతరజో వికార వికసత్ నానాశుశ్రూషా రసః सोऽयं विश्वविसर्गतत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत् त्वं जगतां पते तपतपेत्येवं हि वैहायसीं वाणीमेनमसि स्रवश्रुतिसुखां कुर्वस्तपप्रेरणां कोऽसौ मामवदत् भुमानिति जलापूर्णे जगन्मण्डले दीक्षोत्वीक्ष्य किमभ्यनीक्षितवता वाक्यार्थमुद्भास्यताम् दिव्यं वर्षसहस्रमात्ततपसा तेन त्वमाराधित तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कथापि नो विकृते पाते जगद्भ्यो बहिः शोकक्रोधविमोहसात्वसमुखाः भावास्तु दूरां गता सान्त्रानन्दजरी च यत्र परमज्योतिर्परः प्रकाशात्मके तत्ते तामविभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमणि श्यामावदा तद्विशो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाम् भक्तिप्राप्त ततो विदोन्नत पताः दिव्यन्ति दिव्या जनाः तत्ते तामनिरस्त सर्वसमलं वैकुण्ठरूपं जयेत् नानादिव्यवतु जनैरपि वृता विद्युल्लता तुल्यया विश्वोन्मातनहृत्यकात्रलतया विद्योतितासान्तरा त्वत्पादाम्बोज सौरभैककुतुकान् लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीव दिव्यविभवा तत्ते पतं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकात् या कल्पति प्राकृति श्रीवत्साङ्कितमार्तकौस्तुभमणिच्छायारुणं कारणं विश्वेषां तव रूपमैक्षितमिति तत्ते विभो पातु मे कालाम्बोधकलाय कोमलरुचि चक्रेण चक्रं दिशम् आवृण्वानम् उदारमन्दहसितं स्यन्तप्रसन्नाननं राजत्कम्बुकतारिपङ्कजधर श्रीमद्भुजामण्डलं सृष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोहमुद्वासये दृष्ट्वा सम्प्रतः सम्भ्रमकमलभूः त्वत्पादपादोरुहे हर्षावेशवसंवतो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तथा पातय द्वैताद्वैतभवत्स्वरूपपरमिति आचष्टतं त्वं भजे आदम्रे चरणविनरं विनम्रतमदतं हस्तेन हस्ते स्पृशन् बोधस्ते पविता न सर्गविधिभिः बन्धोऽपि सञ्चायते इत्याभाष्यकिरं प्रदोष्य निधनं तच्चित्तकूटस्वयं सृष्टौ तं मुदैरयः स भगवन्मुल्लासयोल्लागतम् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।